मासी ऐसा गुस्सा करेंगी मामा। नया फेना जर्म क्लीन जो सिर्फ दाग नहीं हटाए 99% तक कीटाणु भी। ये लैब से प्रमाणित है, इसलिए फेना ही लेना। संस्कृत ज्ञानार्णवे रममाणेभ्यः प्रियदर्शकेभ्यः अस्माकं प्रणतिततयः। ज्ञान विज्ञान संस्कृत संस्कृति संवलितायाः वार्तावल्याः नूतनमङ्कं समादाय पुनरुपस्थिताः वयम्। इयमहं सत्यप्रिया। अयि नीरक्षीर विवेकिनः यशस्वन्तः वीक्षकाः, अयं नीतीशोऽपि स्वागतं व्याहरति भवतां समेषां सुहृत् दर्शकानाम्। घनमपि अज्ञानतिमिरम् अपाकरोति ज्ञानशलाकैव इति श्रुतमेवास्माभिः। अतएव सा विद्या या विमुक्तये इति कथनं ध्रुवं सत्यम्। सारमिममेव बोधयति अद्यतनं सुभाषितम्। अनेक संशयोच्छेदि परोक्षार्थस्य दर्शकम् सर्वसलोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। जिस व्यक्ति ने अनेक संदेहों को नष्ट करने वाले, अज्ञात विषयों को समझाने वाले और प्रत्येक व्यक्ति के लिए विषय को स्पष्ट करने वाले शास्त्र को नहीं जाना, वो तो अंधा ही है। One who has not grasped the knowledge which dispels all the doubts, makes known the unknown, and explains the unexplained, is truly blind. सत्यं शास्त्रमेव विनाशयति सकलान् अपि संशयान्, यतः सर्वविधमेव संशयोच्छेदं विधातुं विषयस्य समग्रमपि ज्ञानमपेक्षते एव। विषय वैविध्य ज्ञानं प्रदातुमेव प्रकल्प्यन्ते विविधाः वार्ताः। तर्हि आयान्तु परिपश्यामः प्रवाही वार्ताः। प्रधानमंत्री नरेंद्र मोदी कोविड-19 इत्येतां महामारीं एतत् प्रतिकारपरस्य सूच्यौषधस्य वितरणं चाधृत्य निखिलदेशस्तरीय विविधाह्वान समाधानमाप्तुं विचारविमर्शपरं सर्वदलीयमध्यन्तर्जालीयं समुपवेशनं व्यादधात्। अत्रावसरे तेन निगदितं यत् आगामि सप्ताहेष्वेव स्वदेशस्तरीय सूच्यौषधनिर्माणं स्यात् पूर्णं, यच्च जनस्वास्थ्योद्देश्यमात्रमाधृत्य यथाल्पमूल्यात्मकमपि भवेत्। प्रधानमन्त्रिणा मोदिना पैन IIT USA इत्येतद्द्वारा आयोज्यमानम् अखिल भारतीय प्रौद्योगिकी संस्थानस्य ऐषमः वैश्विकं सम्मेलनं सम्बोधयता वैश्विकमहामारीकालात् पश्चात् चिन्तन नवोन्मेषावधे स्यात् आरब्धः इति सबलं समुद्घुष्टम्। तेनेदमपि प्रोक्तं यत् प्रदर्शन परिवर्तन सिद्धान्तादिकं प्रति प्रतिबद्धमस्ति तदीयं प्रशासनम्। नौसेना प्रमुखः करमवीर सिंह इत्यसौ समुद्घोषयत् यत् कोरोना परं चीनदेश समुत्पादित सीमा संघर्ष रूपं चाह्वानं सहैव सम्मुखीकर्तुं भारतीया नौसेना अस्ति सन्नद्धा सर्वथा। स्वदेश विनिर्मित विमानवाहकपोतस्य INS विक्रान्त इत्यस्य जलावतरण परीक्षणम् अभवत् सफलम्। अयं युद्धपोतः विमानवाहकः सामुद्रिक परीक्षणात् परं नौसेनायां सम्मिल्य स्यात् भारतीय सैन्यबल प्रवर्धकः। अयोध्यायां सरयू नदी समाश्रितं रामायण कथा निरूपकं पर्यटनपोत सौविध्यम् अचिरादेव स्यात् समारब्धम्। एतत् पर्यटनपोत सौविध्योद्देश्यं पवित्र सरयू नदीस्थ प्रसिद्ध घट्टानां यात्राक्रमे श्रद्धालुभ्यः आध्यात्मिकानुभूति प्रदानं वरीवृत्येत। शबरीमला मन्दिरस्य स्वामी प्रसादं निखिलेपि देशे प्रतिभक्तगृहं यावत् प्रापयितुं विनिर्णीतमस्ति भारतीय प्रेषविभागेन। प्रेषविभागीयया केरलराज्यस्थशाखया महत्वपूर्णमुद्देश्यमेतत् सम्पादयितुं त्रावणकोरदेवस्वामी मण्डलेन सहास्ति विहितं साहमत्यख्यापनम्। The winner of the Global Teacher Prize 2020 is Ranjit Desale from India. महाराष्ट्रस्य सोलापुरस्थः प्राथमिकस्तरीयः शिक्षकः रणजीत सिंह डिसलेः 7 कोटि रूप्यकमितं वैश्विक शिक्षक सम्मानं सम्प्राप्स्यते। तस्मै पुरस्कारोऽयं बालिका शिक्षास्तरम् उन्नेतुं QR इति कूटान्वित पाठ्यपुस्तक दिशायां च क्रान्तिं समानेतुमस्ति प्रदीयमानः।
ब्रिटेन देशेन फाइजर बायोएनटेक इत्येताभ्यां समवायाभ्यां कोरोना प्रतिरोधि सूच्यौषध निर्माणाय प्रस्तास्ति स्वीकृतिः। तत्राग्रिम सप्ताहतः एतत् प्रयोगोऽपि स्यात् सुलभायितः। अपरत्र संयुक्त राज्य अमेरिका द्वारापि सूच्यौषधमालक्ष्य नवा योजना अस्ति विनिर्मितप्राया। ऑस्ट्रेलिया देशस्य राजधान्याः केनबरायाः क्रीडाङ्गणे क्रीडिते तृतीय एकदिवसीये संघट्टे हार्दिक रवीन्द्रयोः उत्कृष्ट प्रदर्शनकारणात् विजयमवाप्यापि एकदिवसीय शृङ्खलायां पराजितमभूत् भारतीय क्रिकेट् वृन्दम्। तावत् प्रथमायां 20-20 स्पर्धायाम् अस्ति विजयमाप्तवत् भारतीयं दलम्। ज्ञानेन तु आप्लावितमेव राष्ट्रमस्माकम् अथ विज्ञानेनापि अस्मदीया ज्ञान विज्ञान परम्परैव वर्तते आधुनिक विज्ञान क्षेत्रेऽपि अग्रे नीयमाना। आम्, अधुना तु भारतीयानां कृते गौरवास्पदं क्षणमिदं यत् भारतीयान्तरिक्ष अनुसन्धान संघटनेन नाविक इति शब्दश्लेषेण सह स्वीय प्रणाली विशेषोऽस्ति प्रख्याप्यमानः। भारतीय सनक्षत्र पथ प्रदर्शन प्रणाली वैश्विक स्थिति परिज्ञापिकां प्रणालीमेव पृष्ठीकरोति भारतीये महाद्वीपे। जीपीएस अर्थात ग्लोबल पोजिशनिंग सिस्टम संयुक्त राज्य अमेरिकीय पथ प्रदर्शक प्रणाल्याः अस्याः प्रत्युत्तरे भारतेन आविष्कृतास्ति भारतीय सनक्षत्र पथ प्रदर्शक प्रणाली नाविक इत्याख्या समन्विता। प्रणाल्याः अस्याः उपयोगं कृत्वा समुद्रयानानि जीपीएस इत्यनेन समं स्वस्थितिः ज्ञातुं समर्थानि भविष्यन्ति। सहैव 1500 किलोमीटर परिधिमिते क्षेत्रे एषा प्रणाली क्रियाशीला भविष्यति। नाविक अर्थात नेविगेशन विथ इंडियन कॉन्स्टलेशन इत्येषा प्रणाली भारतीयान्तरिक्षानुसन्धान संघटनेन इसरो इत्यनेन विनिर्मिता। ध्यातव्यमस्ति यत् 2019 वर्षे यदा करगिल क्षेत्रे पाकिस्तानस्य सैन्यबलम् अवैधरूपेण प्रविष्टम् आसीत् तदा भारतीय सेना सर्वप्रथमं तत् क्षेत्रस्य सूचनां वैश्विक स्थिति परिज्ञापक प्रणाल्या प्राप्तुं निहते स्म। परं तात्कालिकेन संयुक्त राज्य अमेरिकीय प्रशासनेन एषा सूचना अन्ततः न एव आसीत् प्रदत्ता। अस्याः घटनायाः अनन्तरं भारतीय प्रशासनेन स्वतंत्र क्षेत्रीयोपग्रह संचरण प्रणाल्याः निर्माणस्य विनिर्णयः कृतः। एवं भारतीयान्तरिक्षानुसन्धान संघटनेन 2013 वर्षे प्रथम भारतीय पथ प्रदर्शकोपग्रह IRNSS-1A इत्येषः अन्तरिक्षे प्रेषितः। अस्मिन्नेव क्रमे भारतीयान्तरिक्षानुसन्धान संघटनेन 7 IRNSS इत्योपग्रहाः अन्तरिक्षे प्रेषिताः। सम्प्रति एते 8 उपग्रहाः जियोसिंक्रोनस अर्थात भूसमकालिक कक्षायाम् अथ जियो स्टेशनरी अर्थात भूस्थिर कक्षायां च 8 दिक्पालाः इव घूर्णनशीलाः सन्ति। अत्याधुनिक प्रौद्योगिक्या निर्मिता नाविक इत्येषा प्रणाली विश्वस्य विभिन्नानां स्थिति परिज्ञापक तंत्राणाम् अपेक्षया भारते 20 मीटर मिताम् इतोपि सूक्ष्म स्तरीयाम् आप्त गणनां कर्तुं शक्नोति। दुनिया के सर्वोत्तम नेविगेशन सिस्टम या जीपीएस में से एक है। ये इतना एक्यूरेट इसलिए है क्योंकि ये इंडियन स्टैंडर्ड टाइम IST का इस्तेमाल करता है, जो कि 2.8 नैनोसेकंड की एक्यूरेसी के साथ दुनिया के सबसे एक्यूरेट समय में से एक। न्यूक्लियर साइंटिस्ट से बात इसलिए कह सकता है क्योंकि IST सीजियम एटॉमिक क्लॉक द्वारा NPL दिल्ली में जनरेट और मेंटेन किया जाता है। न केवलं भारतम् अपि तु भारतीय सीम्नः 1500 किलोमीटर परिधिमितं क्षेत्रं भारतीय सनक्षत्र पथ प्रदर्शक प्रणाल्याः कार्यक्षेत्रे आगतमस्ति। जीपीएस इति संयुक्त राज्य अमेरिकीया वैश्विक पथ प्रदर्शक प्रणाली केवलं एल बैंड इत्यस्याम् आवृत्तिमाधृत्य कार्यमाचरति। परं नाविक इत्याख्या समन्विता अस्मद्देश संबद्धा प्रणाली एस बैंड एल बैंड इति आवृत्तिद्वयाश्रिता सति सम्पादयति विशेषतः स्वकार्यानुष्ठानम्। तावत् इयं नाविक इति पथ प्रदर्शक प्रणाली भारतस्य 1500 किलोमीटर परिधिमिते क्षेत्रे जीपीएस इत्यस्याः प्रणाल्याः अपेक्षया श्रेष्ठत्वम् अस्ति भजमाना। अनया स्वदेशस्तरीयया पथ प्रदर्शक प्रणाल्या हिंद महासागरे समुद्रयानानां पथ प्रदर्शने तदीय संचरणे च साहाय्यमाप्स्यते।
नाविक 8 जियो सिंक्रोनस सैटेलाइट के माध्यम से सर्वश्रेष्ठ इमेज क्वालिटी प्रदान करता है, जो कि अंतरराष्ट्रीय सीमा सुरक्षा, समुद्री नेविगेशन के साथ साथ अन्य महत्वपूर्ण सेवाएं प्रदान करने में एवं देश के विकास में अत्यधिक योगदायक है। अचिरादेव आपत् प्रबंधन, वाहनानुप्रज्ञान, सुनिश्चित समय बोध, मानचित्र निर्माण, पर्यटक पथ प्रदर्शन प्रभृति क्षेत्रेषु नाविक प्रणाल्याः अनुप्रयोगाः द्रष्टुं शक्यन्ते। IRNSS इत्यनया प्रणाल्या प्राथम्येन तु लाभान्विताः भारतीय सामुद्रिकाः धीवराश्च भविष्यन्ति, येभ्यः नाविक इत्येतत् प्रणाली समन्विताः दूरभाषिकानुप्रयोगाः प्रापयिष्यन्ते। विश्वस्य विभिन्न चरिष्णुतंत्र समवायाः क्वालकॉम चिपसेट्स इति स्वप्रौद्योगिकी संपन्न चरिष्णुतंत्रेषु नाविक इत्येतस्याः प्रणाल्याः संयोजनं कृतवन्तः। समग्रतः नाविक इति भारतीय सनक्षत्र पथ प्रदर्शक प्रणाल्या भारतम् आत्मनिर्भरं भवितुं वर्तते अग्रतोऽग्रं प्रवर्धमानम्। भारतीयान्तरिक्षानुसन्धान संघटनाय सन्तु वर्धापनानि। यथा विज्ञानक्षेत्रीयं साफल्यमिदम् अशेषेऽपि जगति आकर्षणम् उत्पादयति, तथैव भारतस्य संस्कृतिः, शास्त्रसाहित्यं च सम्पूर्णजगतः आकर्षणकेन्द्रमेव। आम्, बहवो जनाः भारतमागत्य सर्वदा अत्रस्थाः एव जाताः। बहवः तु स्वदेशं प्राप्य अस्याः संस्कृतेः संवाहकाः संसिद्धाः। दर्शकाः तादृशेषु एव जनेषु भारतस्य सांस्कृतिकदूतरूपेण प्रख्यातः ब्राजीलदेशस्थः वेदान्तविशेषज्ञः जोनस मेसेटी अर्थात् विश्वनाथः वर्ततेद्य अस्माकं त्रिज्या प्रभागीयातिथिः। मुझे जोनस मसेटी के काम के बारे में जानने का मौका मिला, जिन्हें विश्वनाथ के नाम से भी जाना जाता है। जोनस ब्राजील में लोगों को वेदांत और गीता सिखाते हैं। वे विश्व विद्या नाम की एक संस्था चलाते हैं, जो रियो डी जेनेरो से घंटे भर की दूरी पर पेट्रोपोलिस के पहाड़ों में स्थित है। जोनस ने मैकेनिकल इंजीनियरिंग की पढ़ाई करने के बाद स्टॉक मार्केट में अपनी कंपनी में काम किया। बाद में उनका रुझान भारतीय संस्कृति और खासकर वेदांत की तरफ हो गया। स्टॉक से लेकर के स्पिरिचुअलिटी तक वास्तव में उनकी एक लंबी यात्रा है। जोनस मजेती वर्यो भवान खलु अध्यात्म शिखरम स्पृशति। संस्कृत भाषां ब्राजील देशे लोकप्रियां विदधानो अस्ति। अहं प्रसन्नोऽस्मि वार्तावली कार्यक्रमे भवतः स्वागतं व्याहरन्। Thank you very much for the invitation. It's a pleasure to be here. मान्य महोदय, अस्माभिः प्रधानमन्त्रिणः मन की बात इति कार्यक्रमे भवतो विषये वेदितं। सम्प्रति वयं ज्ञातुम् इच्छामो भवतः जोनस मजेती इत्यतः विश्वनाथत्वेन परिवर्तनस्य रोचकयात्राम्। It was a big journey. Actually, before studying Vedanta and yoga, I had no idea what was Indian culture, Vedic tradition. I believe that in a Purva Janma I probably have many connections and have lived in India. But at the same time, when I was like around my 20s, I had this company. It was working very well, very successfully, and I was dealing with people that were like on the top of their career. They were like big names in Brazil. They were like big directors. But one thing was really shocking to me, because when I came close to them, I did not see on them like a person that I would like to be, or a person that even could inspire me, you know. I saw them with a lot of like inner issues, problems at home, or even the way they would talk to the employees were not something nice. So I just like got in a corner where I did not know what to do, because I was having everything that the society asked me to have. I was even being extremely successful, like with 100 employees, working for the biggest companies in Brazil, and at the same time I was not seeing
that happiness was there, or that I was getting there. And all those models that everybody wanted to be like them, I was not wanting to go on this path. So suddenly I had to look for some answers. And by karmas, what can I tell? I just got this idea that I should go to the yoga culture and learn more about it. I was doing asana classes, I was doing mantra classes, I was learning a little bit of Sanskrit and having, let's say, the Advaya Amritam, the nectar of the knowledge, the non-dual knowledge of Vedanta. And suddenly when this knowledge came to me, and I just found it so precious that I was like almost obsessed, like a tennis player, obsessed in studying and learning more. And it was like a gradual process, but very, very strong. I really believe that was some connection of a previous life or something like that that just struck me on that time of my life. And then it was just like a process of rebirth, maybe we could say like this. जोनस महोदय, संस्कृतं प्रति इयति रुचिमत्ता कथं जाता भवतः? किं वैशिष्ट्यं पश्यति अस्यां संस्कृत भाषायां भवान्? Sanskrit language was presented by me just because I was studying Vedanta. This was the path that I have followed. Vedanta came because of this Purushartha Nishchaya, the decisive pursuit, the commitment to learn about myself. So everything that was in the package, I was embracing. Sanskrit was one of these items. But suddenly when I started to learn Sanskrit and understanding the language, I saw that it was like a jewel of the Vedic tradition. Actually, everything that is presented in all the texts is presented in some, let's say, in some indirect form, in the meaning of the words, the etymology, and all that structure. Even the, let's say, the therapeutic process now of growing and etc. This we can find in when we study Sanskrit and we put ourselves in that effort to be there. It's a challenge for the mind. Many obstacles of the mind goes away, vasanas. So it's like a sadhana in itself. So it's a big jewel, and there is no way we can't love it. If you don't love Sanskrit, it means you don't know Sanskrit. That's my point. जोनस महाभागो, विदितमेव समेषां यत् अद्वैत वेदांत ग्रंथः अत्यन्तमेव गूढ़ं प्राचीन भारतीय शास्त्रमस्ति। वैश्विकानां अनेक समस्यानां समाधाने साम्प्रतिक समये शास्त्रमिदं उपयुक्तं कथं सेत्स्यति? कृपया प्रतिपादयतु। When I started learning, every time Tattva-Bodha, for example, when Shankaracharya asks the question and gives the answer and all that process occurs, I was like feeling he was speaking to me. I think the key point of that is the presence of a Sadguru, you know, somebody that has studied and understand the place you are and make the text available for your mindset, your situation, your culture. Because everything that is in the Vedas, they are perennial. They are not for a specific time. They are always true. And this philosophical discussion about happiness, it's something that we are having right now. It's not something old. The only problem is if you don't have the proper teaching, then it may seem that this text, this study, it's not for you. But if you have a proper guidance, I'm sure. प्रेरणा प्रदेयस्मिन् विशिष्टे संवादे ममान्तिमः प्रश्नः अयमस्ति यत् ब्राजील देशे जनाः भारतीय संस्कृतिं कथम् आत्मसात् कुर्वन्तः सन्ति? It's not easy to be in another culture and let's say follow a second culture. Actually, we have to do a lot of adaptations and to be very understanding, because the first thing that we face is a big resistance. And actually for us, all this recognition that
the Prime Minister Modi ji gave us was very significant, because in our lives we are constantly discouraged to study Vedanta, to be in this Indian culture, because it's not our culture. So I just had a feeling that this recognition, acknowledgement that Modi ji has gave us, it will open a lot of doors, because I've heard from my own family that you should not be studying this. This is not your culture. You are losing your time. You are wasting your time. You know, and actually, it's not true. The Vedic culture, it's protected by Bharata, okay, but it's the culture of humanity. Once you start to study it, you know it's something that is precious to everyone, and everyone, if have the correct attitude and respect, should be able to study, to open the books. That's something that it seems right to do. And I feel that this was the vision of Pujya Swami Dayananda, that everybody that is prepared for should study, should be able to study at least. And I can see that now this vision is coming true. ब्राजील देशः प्रायः पादकन्दुकस्य साम्बा नृत्यस्य च कृते प्रसिद्ध्यति, परन्तु भवता तत्र भारतीय संस्कृतेः प्रसारस्य प्रयासः विधीयते, एतदर्थं भवान् धन्यवादार्हः। वार्तावली इति कार्यक्रमेण साकं विशिष्ट संभाषणार्थं तत्र भवते धन्यवादाः। Thank you very much. It's a pleasure to be here, as I've told. And yes, Brazil has samba, has dance, but now we can say that it also has spirituality, and the Vedic culture is coming. I'm very happy. All the best to all of you. Hari Om. बहु समीचीनतया प्रख्यापिताः स्वीय विचाराः जोनस् वर्येण। नूनं वैदेशिकाः विद्वांसः यथा आकृष्टीभूय भारतं प्रति आयान्ति, तथैव वार्तावल्याः दर्शकाः अपि गीतानुवादस्पर्धाप्रभागं प्रति आयान्ति। सत्यम्। अद्य तु गीतानुवादस्पर्धायाः परिणामोद्घोषणदिवसः ननु वीक्षकाणां धैर्यम् अतोपि न परीक्षणीयमस्माभिः। विजेतृनामोद्घोषणं विदधातु। एतत् पाक्षिकं गीतम् अनूद्य स्पर्धामिमां विजयते पटनास्थः विज्ञान विषयाध्येता आदित्य रञ्जनः। अस्य गीतानुवादस्य च संशोधित स्वरूपं सस्वरं प्रयुनक्ति पुनरपि अंकित यशः श्री युगलम्। वर्धापनानि सन्तु विजेत्रे गायकादिभ्यश्च।
अधुनास्ति नूतनस्पर्धागीत प्रख्यापनस्य कालः। प्रियदर्शकाः, इदमस्ति चितमस्माभिः नूतनं स्पर्धागीतम्। यक चतुर नार करके सिंगार, यक चतुर नार करके सिंगार, मेरे मन के द्वार ये घुसत जात, हम मरत जात, अरे हे चतुर नार करके सिंगार, बरसा गग गरि दिसा दरिस ददप परदर कर ददप बाबा कर चतुर नार करके सिंगार। एतस्य गीतस्य यथाशुद्धमनुवादं विधाय प्रेषयन्तु भवन्तः अत्रोल्लिखित कालाभ्यन्तरे। ततः अस्य मासस्यैव 19 दिनाङ्के गीतानुवादस्पर्धा विजेतृनामोद्घोषणं विधास्यते। दर्शकाः, भवन्तः पत्रप्रतिक्रियादि प्रेषणाय एवमेव अन्तर्जालसङ्केतानां समुचितप्रयोगं विधाय अस्मान् कृतार्थयन्तु इति निवेदनम्। प्रिय वीक्षकाः, इदानीं समयोस्ति समायातः प्रयाणस्य। तर्हि पुनरागमनाय अस्मान् अनुज्ञापयन्तु भवन्तः। तावत् स्वास्थ्यं सन्धारयन्तः, शैत्येऽपि उष्णताम् अनुभवन्तु। अनुभावयन्तु च सहैव भावोष्णतामपि। नमो नमः। आप देख रहे हैं डीडी कश्मीर, एहसास कश्मीर का।